విశ్వక్సేనారాధనం సంపూర్ణం. వాద్య నేలకొండ ఓం పూర్వోచ్చరిత ఏవం గుణ విశేషణ విశిష్టాయామస్యాం శ్రీ భగవదాజ్ఞయ భగవత్కైంకర్య రూపం అస్య దేవదేవోత్తమస్య దేవతా సార్వభౌమస్య శ్రీమద అఖిలాండకోటి బ్రహ్మాండ నాయకస్య శ్రీమద అనంతకరుణ విశ్వక్షేనాది దివ్య పరివార పరివృతస్య శ్రీ శ్రీ రాజాదిరాజ గోవింద స్వామిన సన్నిధౌ గర్భమందిర శివనాసిక స్తూపిక మధ్యరంగ మహదాస్థాన గోపుర ప్రాకార పశనాలయ యాగశాలాద్యనేక మంటపశుద్ధ్యర్థం భగవద్ వాసుదేవ శుద్ధి పుణ్యవాచనం కరిష్యే. దక్షిణః పాంతో స్వామిన మనస్సమాహితాం సమాహితా మనస్సస్మః ప్రసీదంతు భవంతః ప్రసన్నా స్మః భగవదనుజ్ఞా పుణ్యాహం వాచయిష్యే వాజ్యతాం పుణ్యాహం భవంతో బ్రువంతో పుణ్యాహం అస్తు పుణ్యాహం స్వస్తిర్భవంతో బ్రువంతో స్వస్తి అస్తు పుణ్యాహం కర్మణి రిద్ధిం భవంతో బ్రువంతో కర్మ హృదయతం హృదయ సమృద్ధిః. ఓం సుదర్శన ధ్యాన సుదర్శనం మహాచక్ర గోవిందస్య కరాయుధ తీక్ష్ణధార మహావేగ సూర్యకోటి సమప్రభ. ఓం సహస్రారహం పటే గాయత్రి. ఓం నమశ్చక్రాయ విద్మహే సహస్రజ్వాలాయ ధీమహే తన్నః సేనాని ప్రచోదయాత్ తన్నః సుదర్శన ప్రచోదయాత్. ఓం నమశ్చక్రాయ విద్మహే సహస్రజ్వాలాయ ధీమహి తన్నో సుదర్శన ప్రచోదయాత్. ओम भूः इदं सुदर्शनमावाहयामि। ओम भूः इदं सुदर्शनमावाहयामि। ओम सुः इदं सुदर्शनमावाहयामि। ओम भूर्भुवः स्वः इदं सुदर्शनमावाहयामि। शङ्खं चक्रं च जापं परुषमशिमिषं शूर्पाशाङ्कुशाग्निं बिभ्राणं वज्रकेटं हलमुशलगदा कुण्ठमग्रदंशकं ज्वालाकेशं त्रिनेत्रं ज्वलकललिबं हारकेयूरभूषं ध्याये षट्कोणसंस्थं सकलरिपुजनप्राणसंहारचक्रं भूखण्डं बालाण्डं बरवविरडं डम्बट्बोरडम्बं डिं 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 डिडिम्बं कमपि दगमैः जम्प जम्पै जम्पैः तुल्यास्तुल्याः धूमा कुमाङ्कै कुमाङ्कैः एतत्ते पूर्णयुक्तं हर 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 पातुं नारसिंहः। ॐ सुदर्शनाय नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पाद्योः पाद्यं पाद्यं समर्पयामि हस्तयोः अर्घ्यं अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि स्थापयामि स्नानम्। ओम आपो हिष्ठामयो बोहतान ऊर्जनामहेरणाय चक्षुषे यो वशिवतमोरसतस्य वाजयते हनः उषतीरिव मातरः तस्मादरङ्गमाम वो यस्य क्षयाय जिन्वत। औपचारिक स्नानं समर्पयामि वस्त्रार्थे अक्षतानि समर्पयामि उपवितार्थे अक्षतानि समर्पयामि गन्धं धारयामि हरिद्राकुङ्कुमचूर्णं समर्पयामि पुष्पैः पूजयामि। सुदर्शनाय नमः। पुष्पैः पूजयामि। ओम श्री सुदर्शनाय नमः। चक्रराजाय नमः। तेजव्यूहाय नमः। महादुतये नमः। सहस्रबाहवे नमः। ओम दीप्ताय नमः। अरुणाक्षाय नमः। प्रतापवते नमः। मणिकादिसङ्काशाय नमः। ओम प्रोतज्वालाभिरञ्जिताय नमः। सौदाम्नि सहस्रबाह्य नमः। ओम मणिकुण्डलशोभिताय नमः। धूपमाग्रापयामि दीपं दर्शयामि यथा वाक्शकदलीफलनिवेदयामि पूगीफलताम्बूलं समर्पयामि हिरण्यगर्भाय नमः। सुवर्णपुष्पदक्षिणानि समर्पयामि सर्वोपचारपूजा समर्पयामि पूरमङ्गलनीराजनं दर्शयामि। चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावह तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानघम् अश्वपूर्वां रथमध्यामस्तिनाथ प्रबोधिनीं श्रियं देवीमुपह्वये श्रीमा देवी च सतां। तां शोष्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामेवोपह्वये श्रियं चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नाशतया त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोतः बिल्वः तस्य फलानि तपसानुदन्तु ताया मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासां मलां ज्येष्ठामलक्ष्मीं नाशयाम्याम् अभूतिं च सर्वाण्यर्णमेघ्रात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीगुं सर्वभूतानां तामेवोपह्वये श्रियं मनस्सामकोटिं वाचः सत्यमहीमही पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनी आपश्रुतिरन्तुस्निग्धानि चिक्लीतवशमे गृहे न च देवी मातारगश्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आर्द्रां यत्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह तां आवह जातवेदो लक्ष्मीं मणपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वान्देयं पुरुषाणहं पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले पद्मादपद्मं मयि सन्निधत्स्व। पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व। श्रियै जातश्रिय आनर्याय श्रियं वयोजनितृभ्यो ददातु। श्रियं वसाना अमृतत्वमायन् भवन्ति सद्यः समिदामितद्योन् श्रिय एवैनं तत्श्रियमादधाति। सन्ततं प्रजावषट्कृतकं सन्धत्तकं सन्धीयते प्रजया पशुभिः य एवं वेद। हरिः ओम्। पुष्पैः पूजयामि। दीपं दर्शयामि। धूपमाग्रापयामि। दीपं दर्शयामि। यथाभागकदलीफल निवेदयामि। सर्वोपचारा समर्पया वरदा भवन्तु। ॐ ॐ शुभगे शिरारोहे शोभयन्ते मुखं मम मुखं हि मम शोभया भूयागं शञ्चबलं कुरु। यामाहाराजमदग्नि श्रद्धायै कामान्यायै मान्तामपि नैयेहं भगेन सर्वशः। ॐ शुभगे शिरारोहे शोभयन्ते मुखं मम मुखं हि मम शोभया भूयागं शञ्चबलं कुरु। यामाहाराजमदग्नि श्रद्धायै कामान्यायै मान्तामपि नैयेहं भगेन सवर्चसा। ॐ राजाधिराजाय प्रसज्ञतायिने नमो वयं वै श्रवणाय कुर्महे। समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु। कुबेराय वैश्रवणाय महाराजाय नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। Next, we shall have the Yagnopavita Dharana. In this ceremony, Lord will accept the Upavita thread, and by this it marks